श्रीदुर्गाष्टोत्तरशतनामस्तोत्रम् ईश्वर उवाच सतनाम प्रवक्ष्यामि शृणुस्व कमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवेत्सति ॐ सती, सती साध्वीभवप्रीता भवानी भवमोचनी चाद्या जयाचार्या त्रिनेत्रासुलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपाः मनोबुद्धिरहङ्कारा चितरूपाचिताचितिः सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ताभाविनी भाव्या भव्या भव्या सदा गतिः साम्भवी देवमाता च प्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटलापाटलावती पट्टाम्बरपरिधाना कलमञ्जीररञ्जिनी अमेय विक्रमा क्रूरा सुन्दरी सूरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता माहेश्वरी चेन्द्री वैष्णवी तथा चामुण्डा चेव वाराहि लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्बशुम्बहननी महिषासुरमर्दिनी मधुकैटवहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्राधारिणी तथा अनेकशस्त्रहस्ता च धारिणी कुमारी चैककन्या च केशोरीयुवतीयतः अप्रौढा चैव प्रौढा च वृद्धमाताबलप्रदा महोदरी मुक्तकेशी कोररूपा महाबला अग्निज्वाला रुद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया शिवदूती शिवदूतिकराली च अनन्तापरमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रपठेन्नित्यम् दुर्गा नाम सताष्टकम् नासाद्यम् विद्यते देवि त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायाम् अयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं पूजयित्वा च ज्ञात्वा देवीं सुरेश्वरीं परया भक्त्या पठेन्नामसताष्टकं तस्य सिद्धिर्भवेद्देवी सर्वे शूरवरेरपि राजानोदासतां यान्ति राज्यश्रियमवाप्नुयात् गोरोचनालक्तकक कुङ्कुमेन सिन्दूरकर्पूरमतुत्रयेण विलिख्य यन्त्रं विधिना विधिग्नो भवेत् सदाधार्यते पुरारिः भोमावास्यानि सामग्रे चन्द्रे सतविषां गते विलिख्य प्रपठेत्स्तोत्रं स भवेत् सम्पदां परम्